धातो रोगानुत्पादनीयम् नामाध्यायम् व्याख्यास्यामः इति हस्माहुरात्रेयादयो महर्षयः वेगान्नधारयेद्वातविन्मूत्रक्षपतक्षुधाम् निद्रागासभ्रमश्वासजृम्भाच्छ्रुच्छर्दिरेतसाम् अथो वातस्य रोधेन गुन्मोदावर्तरुक्लमाः वातमूत्रशकृत्सङ्गदृष्ट्यग्निवधहृद्गदाः स्नेहस्वेदविधिस्तत्र वर्तयो भोजनानि च पारानि वस्तयश्चैव शस्तम् वातानुलोमनम् सकृतः पिण्डिकोद्विष्टप्रधिस्याय शिरोरुज ऊर्ध्ववायुः परीकर्तो हृदयस्योपरोधनम् मुखेन विप्रवृत्तिश्च पूर्वोक्ताश्च मया स्मृताः अङ्गभङ्गश्मरीवस्तिमभ्रमङ्क्षणवेदनाः मूत्रस्य रोधाल् पूर्वे च प्रायो रोगाः सदौषधम् वर्त्यभ्यङ्गावगाहाश्च स्वेदनम् वस्तिवर्म च अन्नपानम् च विड्भेदि विड्रोधोत्थेषु यक्ष्मसु मूत्रयेषु तु पाने च प्राग्भक्रम् शस्यते घृतम् जीर्णान्तिकम् चोत्तमया मात्रया योजनाद्ययम् अवपीडकमेतच्च सप्नितम् धारणात् पुनः उद्गारस्यारुचिः कम्बो निबन्धो हृदयोरसोः आत्मानकासहिध्वाश्च हिध्वावत्तत्र भेषजम् शिरोर्तीन्द्रियदौर्बल्यमन्यास्तम्भार्दितम् क्षुतेः तीक्ष्णधूमञ्जनाघ्राणनावनर्कविलोचनैः प्रवर्तये क्षुतिम् सक्राम् स्नेहस्वेदौ च शीलयेत् शोषङ्गसादबाधिल्यसम्मोहाय भ्रमहृद्यजाः तृष्णाया निग्रहात्तत्र शीतः सर्वो इति रहितः अङ्गभङ्गारुचिद्गानि दास्यशूलभ्रमाः क्षुधा तत्र योग्यम् लघुस्निग्धमुष्णमल्पम् च भोजनम् निद्राया मोहमूर्धाक्षिगौरवालस्य जृम्भिताः अङ्गमर्दश्च तत्रेष्टः स्वप्नः संवाहनानि च कासस्य रोधाल् तद्वृद्धिः श्वासारुचिहृदामयाः शोषो हिध्मा च कार्योऽत्र कासः सुतराम् विधि गुन्महृद्रोगसम्मोहाश्रमश्वासाद्विधारिताल् हितम् निःश्रमणम् तत्र वातघ्नश्च क्रियाक्रमः जृम्भायाः क्षववद्रोगाः सर्वश्चानिलजिद्विधि पीनसाक्षिशिरोरुक् च मन्यास्तम्भारुचिभ्रमः स गुन्माबाष्पतस्तत्र स्वप्नो मद्यम् क्रियाकथा विसत्तकोठकुष्ठक्षिकण्डो पाण्ड्वामयज्ञनाः स कासश्वासहृल्लास व्यङ्गस्वयथवो ममे गण्डूषधूमानाहारान् रूक्षम् भुक्त्वा तदुद्वमः व्यायामः श्रुतिरस्रस्य शस्त्रम् चात्र विरेचनम् सक्षारलवणम् तैलमभ्यङ्गार्थे च शस्यते शुक्लात्तल्स्रवणम् गुह्यवेदनाशयधुर्ज्वर हृद्यथा मूत्रसञ्जन्यभङ्गवृद्ध्यश्मषण्डता ताम्रचूडसुराशानि वस्त्यभ्यङ्गावगाहनम् वस्तिशुद्धिकरैः सिद्धम् भजे क्षीरम् प्रियास्त्रिय तृत्सूडार्तम् दिवीक्षीणम् विद्वमम् वेगरोधिनम् रोगाः सर्वेषु जायन्ते वेगोदीर्णधारणैः निर्दिष्टम् साधनम् तत्र भूयिष्ठम् ये तु तान् प्रति ततश्चानेकथा प्रायः पवनो यत्प्रगुप्यति अन्नपान औषधम् तस्य मुञ्जीतातोऽनुलोमनम् धारयेत्तु सदा वेगान् हितैषी प्रेक्ष्यतेह च लोभेर्ष्याद्वेषमात्सर्य रागादीनम् जितेन्द्रिय यतेत च यथाकालम् मलानाम् शोधनम् प्रति अत्यर्थसञ्चितास्तेः क्रुद्धाः स्युर्जीवितच्छिदः दोषाः कदाचित्कुप्यन्ति जितम् लङ्घनपाचनैः ये तु संशोधनैः शुद्धा न तेषाम् पुनरुद्भव यथाक्रमम् यथा योगम् अत ऊर्ध्वम् प्रयोजयेत् रसानामतिसिद्धानि दृश्ययोगानि कालविल् भेषजक्षपिते पथ्यमाहारयब्रह्मणम् क्रमाल् शालिषष्टिकगोधूममुर्गमम् सघृतादिभिः हृद्य दीपनभैषज्य संयोगाल् रुचिपक्रिदैः साध्वम् गोत्वर्तनस्नान निरूहस्नेहवस्तिभिः
തഥാ ച ലഭത്തെ ശർമ്മ സർവപാവകപാതവം ധീവർണേന്ദ്രിയനൈർമല്യം വൃഷതാം ദൈർഘ്യമായുഷ യേ ഭൂതവിഷവൈവഗ്നി ക്ഷതഭംഗാദിസംഭവാഃ കാമക്രോധഭയാദ്യാശ്ച തേ സ്യുരാഗന്ധവോ ഗതാഃ ത്യാഗഃ പ്രജ്ഞാപരാധാനാം ഇന്ദ്രിയോപശമസ്മൃതി ദേശകാലാത്മവിജ്ഞാനം സദ്വൃത്തസ്യാനുവർത്തനം അഥർവവിഹിതാഃ ശാന്തി പ്രതികൂലഗ്രഹാർച്ചനം ഭൂതാദ്യാസ്പർശനോപായോ നിർദ്ദിഷ്ടം ച പൃഥക് പൃഥക് അനുൽപ്പത്തീസമാസേന വിധിരേവ പ്രദർശിത നിജാഗന്ധുവികാരാണാം ഉൽപ്പന്നാനാം ച ശാന്തയേ ശീതോദ്ഭവം ദോഷജയം വസന്തേ വിശോധയൻ ഗ്രീഷ്മജമഭ്രകാലേ ഘനാത്യയേ വാർഷികമാശു സമ്യക് പ്രാപ്നോതി രോഗാൻ ഋതുജാൻ ന ജാതു നിത്യം ഹിതാഹാരവിഹാരസേവീ സമീക്ഷ്യകാരീ വിഷയേഷ്വസക്ര ദാതാസമ സത്യപര ക്ഷമാവാൻ ആപ്തോപസേവീ ച ഭവത്യരോഗ ഇതി സൂത്രസ്ഥാനേ ചതുർത്ഥോധ്യായ